कल्याण मंदिर मुदार मवद्य भेदी भीता भय प्रदमनिंदित मंग्रिपद्मम् संसार सागर निमज्जद शेष जंतु पूतायमानमभिनम्य जिनेश्वरस्य यस्य स्वयं सुरगुरुर्गरिमाम्बुराशिः स्तोत्रं सुविस्तृतमतिर्न विभुर्विधातुम् तीर्थेश्वरस्य कमठस्मय धूमकेतुस् तस्याहमेष किल संस्तवनं करिष्ये सामान्यतोऽपि तव वर्णयितुं स्वरूप मस्मादृशः कथमधीश भवन्त्यधीशाः धृष्टोऽपि कौशिकशिशुर्यदि वा दिवान्धो रूपं प्ररूपयति किं किल घर्मरश्मेः मोहक्षयादनुभवन्नपि नाथ मर्त्यो नूनं गुणान् गणयितुं न तव क्षमेत कल्पान्तवान्तपयसः प्रकटोऽपि यस्मान् मीयेत केन जलधेर्ननु रत्नराशिः अभ्युद्यतोऽस्मि तव नाथ जडाशयोऽपि कर्तुं स्तवन् लसदसङ्ख्यगुणाकरस्य बालोऽपि किं न निजबाहुयुगं वितत्य विस्तीर्णतां कथयति स्वधियाम्बुराशेः ये योगिनामपि न यान्ति गुणास्तवेश वक्तुं कथं भवति तेषु ममावकाशः
जाता तदेवमसमीक्षितकारितेयम् जल्पन्ति वा निजगिरा ननु पक्षिणोऽपि आस्तामचिन्त्य महिमा जिन संस्तवस्ते नामापि पाति भवतो भवतो जगन्ति तीव्रातपोपहत पान्थ जनान्निदाघे प्रीणाति पद्मसरसः सरसो निलोपि हृद्वर्तिनि त्वयि विभो शिथिली भवन्ति जन्तुः क्षणेन निविडा अपि कर्मबन्धाः सद्यो भुजङ्गममया इव मध्यभाग मभ्यागते वनशिखण्डिनि चन्दनस्य मुच्यन्त एव मनुजाः सहसा जिनेन्द्र रौद्रैरुपद्रवशतैस्त्वयि वीक्षितेऽपि गोस्वामिनिस्फुरिततेजसि दृष्टमात्रे चौरैरिवाशु पशवः प्रपलायमानैः त्वन्तारको जिन कथं भविनान्त एव त्वामुद्वहन्ति हृदयेन यदुत्तरन्तः यद्वादृतिस्तरति यज्जलमेष नून मन्तर्गतस्य मरुतः स किलानुभावः यस्मिन् हरप्रभृतयोऽपि हतप्रभावाः सोऽपि त्वया रतिपतिः क्षपितः क्षणेन विद्यापिताहुतभुजः पयसाथयेन पीतन्न किं तदपि दुर्धरवाडवेन स्वामिन्
ननल्पगरिमाणमपि प्रपन्नास् त्वाञ्जन्तवः कथमहो हृदये दधानाः जन्मोदधिं लघुतरन्त्यतिलाघवेन चिन्त्यो न हन्त महतान् यदि वा प्रभावः क्रोधस्त्वया यदि विभो प्रथमन्निरस्तो ध्वस्तास्तदा वद कथं किल कर्म चौराः प्लोषत्यमुत्र यदि वा शिशिरापि लोके नीलद्रुमाणि विपिनानि न किं हिमानि त्वां योगिनो जिन सदा परमात्मरूप मन्वेषयन्ति हृदयाम्बुजकोशदेशे पूतस्य निर्मलरुचेर्यदि वा किमन्य दक्षस्य सम्भवपदन् ननु कर्णिकायाः ध्यानाज्जिनेश भवतो भविनः क्षणेन देहं विहाय परमात्मदशां व्रजन्ति तीव्रानलादुपलभावमपास्य लोके क्षामीकरत्वमचिरादिव धातुभेदाः अन्तः सदैव जिनयस्य विभाव्यसे त्वम् भव्यैः कथं तदपि नाशयसे शरीरम् एतत् स्वरूपमथ मध्य विवर्तिनो हि यद्विग्रहं प्रशमयन्ति महानुभावाः आत्मा मनीषिभिरयन् त्वदभेदबुद्ध्या ध्यातो जिनेन्द्र भवतीह भवत्प्रभावः पानीयमप्यमृतमित्यनुचिन्त्यमानम्
किन्नामनो विषविकारमपाकरोति त्वामेव वीततमसं परवादिनोऽपि नूनं विभो हरिहरादिधिया प्रपन्नाः किङ्काचकामलिभिरीशसितोऽपि शङ्खो नो गृह्यते विविधवर्णविपर्ययेण धर्मोपदेशसमये सविधानुभावा दास्ताञ्जनो भवति ते तरुरप्यशोकः अभ्युद्गते दिनपतौ समहीरुहोऽपि किं वा विबोधमुपयाति न जीवलोकः चित्रं विभो कथमवाङ्मुखवृन्तमेव विश्वपतत्यविरला सुरपुष्पवृष्टिः त्वद्गोचरे सुमनसां यदि वा मुनीश गच्छन्ति नूनमध एव हि बन्धनानि स्थाने गभीरहृदयो दधिसम्भवायाः पीयूषतान्तव गिरः समुदीरयन्ति पीत्वा यतः परमसम्मदसङ्गभाजो भव्या व्रजन्ति तरसाप्यजरामरत्वम् स्वामिन् सुदूरमवनम्य समुत्पतन्तो मन्ये वदन्ति शुचयः सुरचामरौघाः येऽस्मै नतिं विदधते मुनिपुङ्गवाय ते नूनमूर्ध्वगतयः खलु शुद्धभावाः श्यामं गभीरगिरमुज्ज्वलहेमरत्न सिंहासनस्थमिह भव्यशिखण्डिनस्त्वाम्
आलोकयन्तिरभसेन नदन्तमुच्चैः मिसप्रिंट आलोकयन्तिरभसेन नदन्तमुच्चैः चामीकराद्रिशिरसीव नवाम्बुवाहम् उद्गच्छता तव क्षितिद्युतिमण्डलेन लुप्तच्छदच्छविरशोकतरुर्बभूव सान्निध्यतोऽपि यदि वा तव वीतराग निरागतां व्रजति को न सचेतनोऽपि बोभोः प्रमादमवधूय भजध्वमेन मागत्य निर्वृतिपुरीं प्रति सार्थवाहम् एतन्निवेदयति देव जगत्त्रयाय मन्ये नदन्नभिनभः सुरदुन्दुभिस्ते उद्योतितेषु भवता भुवनेषु नाथ तारान्वितो विधुरयं विहताधिकारः मुक्ताकलापकलितोरुसितात्पत्र व्याजात्रिधा धृततनुर्ध्रुवमभ्युपेतः प्रपूरितजगत्त्रयपिण्डितेन कान्तिप्रताप यशसामिव सञ्चयेन माणिक्यहेमरजतप्रविनिर्मितेन सालत्रयेण भगवन् नभितो विभासि दिव्यस्रजो जिननमत्रिदशाधिपाना मुत्सृज्य रत्नरचितानपि मौलिबन्धान् पादौ श्रयन्ति भवतो यदि वा परत्र
सङ्गमेषु मनसो न रमन्त एव त्वन्नाथ जन्म जलधिर्विपराङ्मुखोऽपि यत्तारयस्य सुमतो निजपृष्ठलग्नान् युक्तं हि पार्थिव नृपस्य सतस्तवैव चित्रं विभो यदसि कर्म विपाकशून्यः विश्वेश्वरोऽपि जनपालक दुर्गतस्त्वम् किं वाक्षरप्रकृतिरप्यलिपिस्त्वमीश अज्ञानवत्यपि सदैव कथञ्चिदेव ज्ञानं त्वयि स्फुरति विश्वविकासहेतु प्राग्भारसंवृतनभांसि रजांसि रोषा दुत्थापितानि कमठेन शठेन यानि छायापितैस्तव न नाथ हताहताशु ग्रस्तस्त्वमीभिरयमेव परन्दुरात्मा यद्गर्जदूर्जितघनौघमदभ्रभीम भ्रश्यत्तडिन्मुसलमांसलघोरधारम् दैत्येन मुक्तमथ दुस्तरवारिदध्रे तेनैव तस्य जिनदुस्तरवारिकृत्यम् ध्वस्तोर्ध्वकेशविकृताकृतिमर्त्यमुण्डः प्रालम्बभृद्भयदवक्त्रविनिर्यदग्निः प्रीतव्रजः प्रतिभवन्तमपीरितो यः सोऽस्याभवत् प्रतिभवन् भवदुःखहेतुः धन्यास्त एव भुवनाधिपये त्रिसन्ध्य माराधयन्ति विधिवत्
विधुतान्यकृत्याः भक्त्युल्लसत्पुलकपक्ष्मलदेहदेशाः पादद्वयं तव विभो भुवि जन्मभाजः अस्मिन्नपार भववारिनिधौ मुनीश मन्येन मे श्रवणगोचरतां गतोऽसि आकर्णिते तु तव गोत्रपवित्रमन्त्रे किं वा विपद्विषधरी सविधं समेति जन्मान्तरेऽपि तव पादयुगन्नदेव मन्ये मया महितमीहितदानदक्षम् तेनेह जन्मनि मुनीश पराभवानाम् जातो निकेतनमहं मथिताशयानाम् नूनं न मोहतिमिरावृतलोचनेन पूर्वं विभो सकृदपि प्रविलोकितोऽसि मर्माविधो विधुरयन्ति हि मामनर्थाः प्रोद्यत्प्रबन्धगतयः कथमन्यथैते आकर्णितोऽपि महितोऽपि निरीक्षितोऽपि नूनं न चेतसि मया विधृतोऽसि भक्त्या जातोऽस्मि तेन जनबान्धव दुःखपात्रम् यस्मात् क्रियाः प्रतिफलन्ति न भावशून्याः त्वन्नाथ दुःखि जनवत्सल हे शरण्य कारुण्यपुण्यवसते वशिनां वरेण्य भक्त्यानते मयि महेश दयां विधाय दुःखाङ्कुरोद्दलन तत्परतां विधेहि
निःसंख्य सार शरणं शरणं शरण्य मासाद्य सादितरिपुप्रथितावदानम् त्वत्पादपङ्कजमपि प्रणिधानवन्द्यो वन्द्योऽस्मि चेत् भुवन पावन हाहतोऽस्मि देवेन्द्र वन्द्य विदिताखिल वस्तुसार संसार तारक विभो भुवनाधिनाथ त्रायस्वदेव करुणाहृद मां पुनीः सीदन्तमद्य भयदव्यसनाम्बुराशिः यद्यस्ति नाथ भवदङ्घ्रिसरोरुहाणाम् भक्तेः फलं किमपि सन्ततसञ्चितायाः तन्मे त्वदेकशरणस्य शरण्यभूयाः स्वामी त्वमेव भुवनेत्र भवान्तरेऽपि इत्थं समाहितधियो विधिवज्जिनेन्द्र सान्द्रोल्लसत्पुलककञ्चुकिताङ्गभागाः त्वद्बिम्बनिर्मलमुखाम्बुजबद्धलक्ष्या ये संस्तवन्तव विभो रचयन्ति भव्याः जननयन कुमुदचन्द्र प्रभास्वराः स्वर्गसम्पदो भुक्त्वा ते विगलितमलनिचया अचिरान्मोक्षं प्रपद्यन्ते। स्तोत्र पठन में मेरे द्वारा यदि जो कहीं कहीं प्रमाद से कुछ अर्थ वाक्य पद मात्रा छूट गई, सरस्वती मेरी उस त्रुटि को कृपया क्षमा करें और मुझे कैवल्य धाम में मां अविलंब धरे। वांछित फलदात्री चिंतामणि सदृश मात तेरा, वंदन करने वाले मुझको मिले पता मेरा। बोधि समाधि विशुद्ध भावना आत्म सिद्धि मुझको मिले और मैं पा जाऊं मां मोक्ष महासुख को।